तद्मा पीत इव दृश्यते शीतेनाव्यथयन्निव रुरुदक्ष इव दृश्यते ह्लादयते ज्वलतश्चैव शाम्यतश्चास्य चक्षुषी। या वै प्रजा भृगश्यन्ते संवत्सरात्ता भृगश्यन्ते याः प्रतितिष्ठन्ति संवत्सरे ताः प्रतितिष्ठन्ति वर्षाभ्य इत्यर्थः। अक्षिदुःखोत्थितस्यैव विप्रसन्ने कनीनिके आङ्क्ते चाद्गणं नास्ति ऋभूणां तन्निबोधत। कनकाभानि वासागंसि अहतानि निबोधत। अन्नमश्नीत मृज्मीत अहं वो जीवनप्रदः। एतावाचः प्रयुज्यन्ते शरद्यत्रोपदृश्यते। अभिधून्वन्तोऽभिघ्नन्त इव वातवन्तो मरुद्गणाः। अमुतो जेतुमिषुमुखमिव सन्नद्धाः सह ददृशेह। अपध्वस्तैर्वस्तिवर्णैरिव विशिखासः कपर्दिनः। अक्रुद्धस्य योत्स्यमानस्य क्रुद्धस्येव लोहिनी। हेमतश्चक्षुषी विद्यात् अक्ष्णयोः क्षिपणोरिव। दुर्भिक्षं देवलोकेषु मनूनामुदकं गृहे। एतावाचः प्रवदन्तीः वैद्युतो यान्ति शैशिरीः। ता अग्निः पवमाना अन्वैक्षत इह जीविकामपरिपश्यन् तस्यैषा भवति। इहैव हवस्वतपसः मरुतः सूर्यस्त्वचः शर्म सप्रथा आवृणे। अतिताम्राणि वासागंसि अष्टिवज्री शतघ्नी च विश्वे देवा विप्रहरन्ति। अग्निजिह्वा असश्चत नैव देवो न मर्त्यः। न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः। मातृकच्चन विद्यते दिव्यस्यैका धनुराग्निः पृथिव्यामपराश्रिता। तस्येन्द्रो वम्रीरूपेण धनुर्जामाच्छिनत्स्वयं। तदिन्द्रधनुरित्यजम् अभ्रवर्णेषु चक्षते। एतदेव संयो बार्हस्पत्यस्य। एतद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुराग्निः शिर उत्पिपेश स प्रवर्ग्योऽभवत्। तस्माद्यः स प्रवर्गेण यज्ञेन यजते रुद्रस्य स शिरः प्रतिदधाति। नैनगं रुद्र आरुको भवति य एवं वेद। अत्यूर्ध्वाक्षोतिरश्चात् शिशिरः प्रदृश्यते। नैव रूपं न वासांसि न चक्षुः प्रतिदृश्यते। अन्योन्यं तु न हि गस्रातः सतस्तद्देव लक्षणं। लोहितोक्ष्णीशारशीर्ष्णिः सूर्यस्योदयनं प्रति। त्वं करोषि न्यञ्जलिकां त्वं करोषि निजानुकां निजानुका मे न्यञ्जलिका अमी वाचमुपासतामिति। तस्मै सर्व ऋतवो नमन्ते मर्यादाकरत्वात् प्रपुरोधां ब्राह्मण आप्नोति। य एवं वेद स खलु संवत्सर एतैः सेनानीभिः सह इन्द्राय सर्वान् कामानभिवहति स द्रप्सः तस्यैषा भवति। अवद्रप्सो अगंशुमतीमतिष्ठत इयानः कृष्णो दशभिः सहस्रैः आवर्तमिन्द्रश्चाधमन्तम् उपस्नुहितं नृमणामथद्रामिति। एतयैवेन्द्रः सह असुरान् परिवृश्चति पृथिव्यगंशुमती तामन्ववस्थितः संवत्सरो दिवं च नैवं विदुषाचार्यान्ते वासिनौ अन्योन्यस्मै द्रुह्यातां यो द्रुह्यति भ्रश्यते स्वर्गाल्लोकात् इत्रितुमण्डलानि सूर्यमण्डलान्याख्यायिकाः अत ऊर्ध्वगं सनिर्वचनाः। आरोगो भ्राजः पटरः पतङ्गः स्वर्णरो ज्योतिषीमान् विभासः ते अस्मै सर्वे दिवमातपन्ति ऊर्जं दुहाना अनपस्फुरन्त इति। कश्यपोऽष्टमः समहामेरुन्न जहाति तस्यैषा भवति। यत्ते शिल्पं कश्यपरोचनावत इन्द्रियावत् पुष्कलं चित्रभानु यस्मिन् सूर्या अर्पिताः सप्तसाकं तस्मिन् राजानमधिविश्रये ममिति। ते अस्मै सर्वे कश्यपाज्ज्योतिर्लभन्ते तान् सोमः कश्यपादधिनिर्धमति भ्रस्ता कर्मकृदि वैवं प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्याः प्राणाः सूर्या इत्याचार्याः। अपश्यमहमेतान् सप्त सूर्यानिति पञ्चकर्णो वात्स्यायनः सप्तकर्णश्च प्लाक्षिः आनुश्रविक एव नौ कश्यप इति। उभौ वेदयिते नहि शेकुमिव महामेरुं गन्तुम्। अपश्यमहमेतत्सूर्यमण्डलं परिवर्तमानं गार्ग्यः प्राणत्रातः गच्छन्तमहामेरुम् एकं चाजहतं भ्राजपटरपतङ्गानिहने निष्तिष्ठन्नातपन्ति तस्मादिह तप्त्रितपाः अमुत्रेतरे तस्मादिहातप्त्रितपाः तेषामेषा भवति। सप्तसूर्यादिवमनुप्रविष्टाः तानन्वेति पथिभिर्दक्षिणावान् ते अस्मै सर्वे घृतमातपन्ति ऊर्जं दुहाना अनपस्फुरन्त इति। सप्तर्त्विजसूर्या इत्याचार्याः तेषामेषा भवति। सप्तदिशो नानासूर्याः सप्त होतार ऋत्विजः देवा आदित्या ये सप्त तेभिः सोमा आभिरक्षण इति। तदप्याम्नायः दिग्भ्राज ऋतून् करोति। एतयैवावृता सहस्रसूर्यताया इति वैशम्पायनः। तस्यैषा भवति यद्याव इन्द्रते शतग्ं शतं भूमीः उत स्युः नत्वा वज्रिन् सहस्रगं सूर्याः अनुन जातमष्टरोदसी इति। नानालिङ्गत्वादृतूनां नानासूर्यत्वम् अष्टौ तु व्यवसिता इति। सूर्यमण्डलान्यष्टात् ऊर्ध्वं तेषामेषा भवति। चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्थुश्चेति क्वेदमभ्रन्निविशते क्वायगं संवत्सरो मिथः क्वाहः क्वेयन्देवरात्रि क्वमासा ऋतवश्रिताः अर्धमासा मुहूर्ताः निमेषास्तुटिभिः सह क्वेमा आपो निविशन्ते यदितो यान्ति सम्प्रति काला अप्सु निविशन्ते आपसूर्ये समाहिताः अभ्राण्यपः प्रपद्यन्ते विद्युत्सूर्ये समाहिताः अनवर्णे इमे भूमि इयं चासौ च रोदसी किगस्वेदत्रान्तरा भूतं येनेमे विधृते उभे विष्णुना विधृते भूमि इति वत्स्यस्य वेदना। इरावती धेनुमतिः भूतं सूयवसिनी मनुषे दशस्ये व्यष्टभ्नाद्रोदसी विष्णवेते दाधर्थ पृथिवीमभितो मयूखैः किं तद्विष्णोर्बलमाहुः का दीप्तिः किं परायणम् एको यद्धारयद्देवः रेजति रोदसी उभे वाताद्विष्णोर्बलमाहुः अक्षरा दीप्तिरुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवश्चैव एतदस्य परायणम् पृच्छामि त्वा परं मृत्युम् अवमं मध्यमञ्चतुं लोकं च पुण्यपापानाम् एतत् पृच्छामि सम्प्रति अमुमाहुः परं मृत्युं पवमानं तु मध्यमम् अग्निरेवावमो मृत्युः चन्द्रमाश्चतुरुच्यते अनाभोगाः परं मृत्युं पापाः संयन्ति सर्वदा आभोगास्त्वेव संयन्ति यत्र पुण्यकृतो जनाः ततो मध्यममायन्ति चतुमग्निं च सम्प्रति पृच्छामि त्वा पापकृतः। यत्र यातयते यमः। त्वन्नस्तद्ब्रह्मन् प्रब्रूहि यदि वेत्थासतो गृहान्। कश्यपादुदिताः सूर्याः पापान्निर्घ्नन्ति सर्वदा। रोदस्योरन्तर्देशेषु तत्र न्यस्यन्ते वासवैः। ते शरीराः प्रपद्यन्ते यदा पुण्यस्य कर्मणः। अपान्यपादके शासः तत्र ते योनिजा जनाः। मृत्वा पुनर्मृत्युमापद्यन्ते अद्यमानास्वकर्मभिः। आशातिकाः क्रिमय इव ततः पूयन्ते वासवै। अपैतं मृत्युं जयति य एवं वेद स खल्वैवं विद्ब्राह्मणः दीर्घश्रुत्तमो भवति। कश्यपस्यातिथिसिद्धगमनः तस्यैषा भवति। आयस्मिन् सप्तवा वासवाः रोहन्ति पूर्व्यारुहः ऋषिरः दीर्घश्रुत्तमः। इन्द्रस्य घर्मो अतिथिरिति कश्यपः पश्यको भवति। यत्सर्वं परिपश्यतीति सौक्ष्म्यात्। अथाग्नेरष्टपुरुषस्य तस्यैषा भवति। अग्नेनयः सुपथा राये अस्मान् विश्वानि देव वयुनानि विद्वान्। यूयोध्यस्मज्जुहुराणमेनः भूयिष्ठान्ते नमोक्तिं विधेमेति। अग्निश्च जातवेदाश्च सहोजा अजिरा प्रभुः। वैश्वानरो नर्यापाश्च पङ्क्तिराधाश्च सप्तमः विसर्पेवाष्टमोऽग्नीनाम्। एतेष्टौ वसवः क्षिता इति। यथर्त्वेवाग्नेरर्चिर्वर्णविशेषाः नीलार्चिश्च पीतका अर्चिश्चेति। अथ वायोरेकादशपुरुषस्यैकादशस्त्रीकस्य प्रभ्राजमाना व्यवदाताः। याश्च वासुकी वैद्युताः रजताः परुषाः श्यामाः कपिला अतिलोहिताः। ऊर्ध्वा अवपतन्ताश्च वैद्युत इत्येकादश। नैनं वैद्युतो हिनस्ति य एवं वेद। स होवाच व्यासः पाराशर्यः। विद्युत्वधमेवाहं मृत्युमैच्छमिति। न त्वकामगं हन्ति य एवं वेद। य एवं वेद। अथ गन्धर्वगणाः स्वानभ्राट अङ्घारिर्बम्भारिः हस्तः सुहस्तः कृशानुर्विश्वावसुः मूर्धन्वान्सूर्यवर्चाः कृतिरित्येकादश गन्धर्वगणाः। देवाश्च महादेवाः रश्मयश्च देवागरगिरः। नयनङ्गरोहिनस्ति य एवं वेद। गौरीमिमाय सलिलानि तक्षति। एकपदी द्विपदी सा चतुष्पदी। अष्टापदी नवपदी बभूवुषी। सहस्राक्षरा परमे व्योमन्निति वाचो विशेषणम्। अथ निगदव्याख्याताः ताननुक्रमिष्यामः। वराहवस्वतपसः विद्युन्महसो धूपयः श्वापयो गृहमेधाश्चेत्येते ये चेमे शीमे विद्विषः पर्जन्याः सप्त पृथिवीमभिवर्षन्ति वृष्टिभिरिति एतयैव विभक्तिविपरीताः सप्तभिर्वातैरुदीरिताः। अमून् लोकानभिवर्षन्ति तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवचाहभिः। भूमिं पर्जन्या जिन्वन्ति दिवं जिन्वन्त्यग्नय इति यदक्षरं भूतकृतं विश्वे देवा उपासते। महर्षिमस्य गोप्तारं जमदग्निमकुर्वत जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः। राज्ञः सोमस्य तृप्तासः ब्रह्मणा वीर्यावता शिवानः प्रदिशो दिशः तच्छंयोरावृणीमहे। गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे। सोमपा असोमपा इति निगदौ व्याख्याताः। सहस्रवृदियं भूमिः परं व्योम सहस्रवृत अश्विना भुज्जुना सत्या विश्वस्य जगतस्पति जाया भूमिः पतिर्व्योम मिथुनन्ता अतुर्यथुः पुत्रो बृहस्पतिरुद्रः सरमा इति श्रीपुमम्। शुक्रं वा मन्यद्य यजतं वा मन्यत विषुरूपे अहनि द्यौरिवस्थः विश्वाहि माया अवथस्वधावन्तौ भद्रा वा आं पूषणा विहरातिरस्तु वासा आत्यौ चित्रौ जगतो निधानौ द्यावा भूमि चरथः सखायौ तावश्विना रासभाश्वाहवं हवं मे। शुभस्पति आगतगं सूर्यया सह त्युग्रोह भुज्जुमश्विनोदमेघे रयिन्न कश्चिन्मम्रुवाम् अवाहाहा तमोहथुर्नाभिरात्मन्वतीभिः अन्तरिक्षपृडभिरपोदकाभिः तिस्रः क्षपस्त्री रहाति व्रजद्भिः नासत्या भुज्जुमुहथुः पतङ्गैः समुद्रस्य धन्वन्नार्द्रस्य पारे त्रिभिरथैः शतपद्भिः षडश्वैः सवितारं वितन्वतम् अनुबध्नाति शाम्बरः आपपूर्षम्बरश्चैव सवितारेपसो भवत। थगं सुतृप्तं विदित्वैव बहुसो मा गिरं वशि अन्वेति तुग्रोवक्रियान्तम् आयसूयान् सोमतृप्सुषु ससंग्रामस्तमोद्योतः वाचो गाः पिपाति तत् स तद्गोभिस्तवात्येत्यन्ये रक्षसानन्वेताश्च ये अन्वेति परिवृत्यास्तः एवमेतौ स्थो अश्विना ते एते द्युः पृथिव्योः अहरहर्गर्भं दधाथे तयोरेतौ वत्सावहो रात्रे पृथिव्या अहः अहः दिवो रात्रिः ता अविसृष्टौ दंपती एव भवतः तयोरेतौ वत्सौ अग्निश्चादित्यश्च दित्यश्च रात्रेर्वत्सः श्वेत आदित्यः अह्नोऽग्निः ताम्रो अरुणः ता अविसृष्टौ दंपती एव भवतः तयोरेतौ वत्सौ वृत्रश्च वैद्युतश्च अग्नेर्वृत्रः वैद्युत आदित्यस्य ता अविसृष्टौ दंपती एव भवतः तयोरेतौ वत्सौ उष्मा च निहारश्च वृत्रस्योष्मा वैद्युतस्य निहारः तौ तावेव प्रतिपद्येते सेयगं रात्रिगर्भिणी पुत्रेण संवसति तस्या वा एतदुल्बणं यद्रात्रौ रश्मयः यथा गोर्गर्भिण्या उल्बणम् एवमेतस्या उल्बणम् प्रजयिष्णुः प्रजया च पशुभिश्च भवति य एवं वेद एतमुद्यन्तमपियन्तं चेति आदित्यः पुण्यस्य वत्सः अथ पवित्राङ्गिरसः पवित्रवन्तः परि वाजमासते पितैषां प्रत्नो अभिरक्षति व्रतं महस्समुद्रं वरुणस्तिरोदधे धीरा धीरा इच्छेकुर्धरुणेष्वारभं पवित्रं ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः अतप्त तनूर्न तदामो अश्नुते श्रुता स इद्वहन्तस्तत्समाशत ब्रह्मा देवानाम् असतः सद्येततक्षुः ऋषयः सप्तात्रिश्च यत सर्वे त्रयो अगस्त्यश्च नक्षत्रैः वसन् अथ सवितुश्शावाश्वस्यावर्ती कामस्य अमीय वृक्षा निहिता स उच्चा नक्तं ददृश्रे कुहाचिद्दिवेयुः अदब्धानि वरुणस्य व्रतानि विचाकश्चन्द्रमा नक्षत्रमेति तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् तत्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगं सर्वधातमं तुरं भगस्य धीमहि अपागुहत सविता तृभीन। सर्वान् दिवो अन्धसः नक्तन्तान्यभवन् दृशे अस्थ्यस्ना सम्भविष्यामः नाम नामैव नाम मे नपुंसकं पुमागस्त्यस्मि स्थावरोऽस्म्यथ जङ्गमः यजेयक्षि यष्टाहे च मया भूतान्ययक्षत पशवो मम भूतानि अनुबन्ध्योऽस्म्यहं विभुः श्रियः सतीः ता उमे पुगंस आहुः पश्यदक्षण्वान्न विचेतदन्धः कवीर्यः पुत्रस्य इमा चिकेत यस्ता विजानान् सवितुः पिता सत अन्धो मणिमन्विन्दत तमनङ्गुलिरावयत अग्रीवः प्रत्यमुञ्चत तमजिह्वा असश्चत ऊर्ध्वमूलमवाक्शाखम् वृक्षं यो वेद सम्प्रति न स जातो जनश्रद्दध्यात् मृत्युर्मामारयादिति दितिः हसितगं रुदितं गीतं वीणापणवलासितं मृतं जीवं च यत्किञ्चित् अङ्गानि स्नेव विद्धि तत् अतृष्यगसृष्यध्यायत अस्माज्जाता मे मिथूचरन्न पुत्रो निरृत्या वै देहः अचेतायश्च चेतनः सतं मणिमन्विन्दत सोऽनङ्गुलिरावयत सोऽग्रीवः प्रत्यमुञ्चत सोजिह्वो असश्चत नैतं ऋषिं विदित्वा नगरं प्रविशेत यदि प्रविशेत मिथौ चरित्वा प्रविशेत तत्सम्भवस्य व्रतम् आतमग्ने रथं तिष्ठ एका आश्वमेकयोजनम् एकचक्रमेकधुरं वातध्राजिगतिं विभो नरिष्यति न व्यथते नास्याक्षो यातु सज्जति यच्छ्वेतान् रोहितागश्चाग्नेः रथे युक्त्वा धितिष्ठति एकया च दशभिश्च स्वभूते द्वाभ्यामिष्टये विगंशत्या च तिसृभिश्च वहसे त्रिगंशता च नियुद्भिर्वायविहता विमुञ्च आतनुष्व प्रतनुष्व उद्धमाधम सन्धम आदित्ये चन्द्रवर्णानां गर्भमाधेहि यः पुमान् इतः सिक्तगं सूर्यगतं चन्द्रमसे रसं कृधि वारादञ्जनयाग्रेऽग्निं य एको रुद्र उच्यते असङ्ख्याता सहस्राणि स्मर्यते न च दृश्यते। एवमेतन्निबोधत आमन्त्रैरिन्द्र हरिभिः याहि मयूररोमभिः मा त्वा केचिन्नियेमुरिन्न पाशिनः दधन्वेव ता इहि मामन्त्रैरिन्द्र हरिभिः यामि मयूररोमभिः मा केचिन्नियेमुरिन्न पाशिनः निधन्वेव ताम् इमि अणुभिश्च महद्भिश्च निगृष्वैरसमायुतैः। कालैर्हरित्वमापन्नैः ऐन्द्रायाहि सहस्रयुक अग्निर्विभ्राष्टिवसनः वायुश्वेतसिकदृकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव। सुब्रह्मण्योगं सुब्रह्मण्योगं सुब्रह्मण्यो इन्द्रागच्छ हरिव आगच्छ मेधातिथेः मेषवृषणश्वस्य मेने गौरावस्कन्दिन्नाहल्यायैजार कौशिकब्राह्मणगौतम ब्रुवाण अरुणाश्वा इहागताः वसवः पृथिवीक्षितः अष्टौ दिग्वाससोऽग्नयः अग्निश्च जातवेदाश्चेत्येते ताम्राश्वास्ताम्ररथाः ताम्रवर्णास्तथासिताः दण्डहस्ताः इतो रुद्राः पराङ्गताः। उक्तगस्थानं प्रमाणं च पुरयित बृहस्पतिश्च सविता च विश्वरूपैरिहागतां रथो नोदकवर्त्मना अप्सुषा इति तद्वयोः उक्तो वेशो वासागंसि च कालावयवानामितः प्रतीच्या वासात्या इत्यश्विनोः कोऽन्तरिक्षे शब्दं करोतीति वासिष्ठो रौहिणो मीमागंसाञ्चक्रे तस्यैषा भवति वाश्रेव विद्युदिति ब्रह्मण उदरणमसि ब्रह्मण उदीरणमसि ब्रह्मण आस्तरणमसि ब्रह्मण उपस्तरणमसि। अपक्रामत गर्भिण्यः अष्टयोनिमष्टपुत्राम् अष्टपत्नीमिमां महीम् अहं वेद न मे मृत्युः न चामृत्युरघाहरत। अष्टयोन्यष्टपुत्रम् अष्टपदिदमन्तरिक्षम् अहं वेद न मे मृत्युः न चामृत्युरघाहरत। अष्टयोनिमष्टपुत्राम् अष्टपत्नीममूं दिवम् अहं वेद न मे मृत्युः न चामृत्युरघाहरत। सूत्रामाणं महीमूषु अदितिर्द्यौरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्च जनाः अदितिर्जातमदितिर्जनित्वम् अष्टौ पुत्रास्सो अदितेः ये जातास्तन्वः परि देवाम् उपप्रैत्सप्तभिः परामार्ताण्डमास्यत सप्तभिः पुत्रैरदितिः उपप्रैत्पूर्व्यं युगं प्रजायै मृत्यवे तत परामार्ताण्डमाभरदिति ताननुक्रमिष्यामः। मित्रश्च वरुणश्च धाता च आर्यमा च अगंशश्च भगश्च इन्द्रश्च विवस्वागंश्चेत्येते हिरण्यगर्भो हगंसशुचिषत ब्रह्मजज्ञानं तदित्पदमिति गर्भः प्राजापत्यः। अथ पुरुषः सप्तपुरुषः। यथास्थानं गर्भिण्यः। योऽसौ तपन्नुदेति स सर्वेषां भूतानां प्राणानादायोदेति। मामे ए प्रजाया मा पशूनां मा मम प्राणानादायोदगाः। असौ योऽस्तमेति स सर्वेषां भूतानां प्राणानादायास्तमेति। मामे ए प्रजाया मा पशूनां मा मम प्राणानादायास्तङ्गाः। असौ य आपूर्यति स सर्वेषां भूतानां प्राणैरापूर्यति। मामे ए प्रजाया मा पशूनां मा मम प्राणैरापूरिष्ठाः। असौ योपक्षीयति स सर्वेषां भूतानां प्राणैरपक्षीयति। मामे ए प्रजाया मा पशूनां मा मम प्राणैरपक्षेष्ठाः। अमूनि नक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च। मामे ए प्रजाया मा पशूनां मा मम प्राणैरपप्रसृपतमोत्सृपत। इमे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च। मामे ए प्रजाया मा पशूनां मा मम प्राणैरपप्रसृपतमोत्सृपत। इम ऋतवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च। मामे ए प्रजाया मा पशूनां मा मम प्राणैरपप्रसृपतमोत्सृपत। अयगं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च।